I bless you all. Let you all open all your three eyes and manifest the powers of Mahasadashiva. Om Nityananda Paramashivoham. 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 We welcome all the devotees, all the viewers who are with us for this auspicious occasion of the Prana Pratishtha of Shri Ramachandra Prabhu in the Rama Janmabhoomi Kshetra, the Ayodhya. In the Treta Yuga, under the very Kalpa Vriksha, which is now the heart of the Adi Kailasa Nityananda Sarvajna Peetham, Bhagavan Shri Ramachandra Prabhu revealed the Muktika Upanishad at the request of Shri Hanuman. Shri Ramachandra Prabhu is the first Vyasa, the compiler of Vedas, who compiled all the 108 Upanishads in order. Shri Ramachandra Prabhu reveals the deepest sacred secrets about the 4 types of mukti and also the glory, the greatness of the Ramanama in the Muktika Upanishad. On the auspicious occasion of the Prana Pratishtha of Sri Ramachandra Prabhu in the Janmabhoomi Kshetra of Ayodhya Nagari, all the Kailasas around the globe join us for the chanting of the Muktika Upanishad today. Let us now begin with the Sadguru Vandanam, invoking the presence of our beloved Bhagavan, the Supreme Pontiff of Hinduism, Bhagavan Shri Nityananda Paramashivam. Om Paramasukadam Kevalam Jnanamurtim Dvandvadidam Gagasadrisham Tattvamasyadilaksham Ekam Nityam Vimalamachalam Sarvadi Sakshibhutam Bhavaditam Trigunarahitam Sadgurum Tam Namami. Nityanandeshwara Paramashiva Samarambham Nityanandeshwari Paramashiva Shakti Madhyamam Nityananda Paryantam Vande Guru Paramparam. Lalate Tripundre Nitila Krita Kasturi Tilakaha Spuranmala Dhara Spurita Katika Upina Vasanaha Dadhano Dustaram Shiraki Palirajam Yasikalam Pradeepa Sarvesham Arunagiri Yogi Vijayate. Now we'll be entering into the Muktika Upanishad. All of you can repeat once after we chant. Ishadhyashtottarashata Vedantapatalasayam Muktikopanishadvedyam Ramachandrapadam bhaje Harihi Om Purnamadav Purnamidam Purnat Purnamudachyate
पूर्णस्य पूर्णस्य पूर्णमादाय पूर्णमादाय पूर्णमेवावशिष्यते शिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। ॐ अयोध्यानगरे रम्ये ॐ अयोध्यानगरे रम्ये रत्नमण्डपमध्यमे रत्नमण्डपमध्यमे सीता भरत सौमित्री सीता भरत सौमित्री शत्रुघ्नाद्यैः समन्वितम् शत्रुघ्नाद्यै समन्वितम् सनकाद्यैर्मुनिगणैः शनकाद्यैर्मुनिगणैः वसिष्ठाद्यैर्षुकादिभिः वसिष्ठाद्यैर्षुकादिभिः अन्यैर्भागवतैश्चापि अन्यैर्भागवतैश्चापि स्तूयमानमहर्निशम् स्तूयमानमहर्निशम् धीविक्रिया सहस्राणाम् विक्रिया सहस्राणाम् साक्षिणं निर्विकारिणम् साक्षिणं निर्विकारिणम् स्वरूपध्याननिरतम् स्वरूपध्याननिरतम् समाधिविरमे हरिम् समाधिविरमे हरिम् भक्त्या शुश्रूषया रामम् भक्त्या शुश्रूषया रामम् स्तुवन् पप्रच्छ मारुतिः स्तुवन् पप्रच्छ मारुतिः रामत्वं परमात्मासि रामत्वं परमात्मासि सच्चिदानन्दविग्रहः सच्चिदानन्दविग्रहः इदानीं त्वां रघुश्रेष्ठ इदानीं त्वां रघुश्रेष्ठ प्रणमामि मुहुर्मुहुः प्रणमामि मुहुर्मुहुः त्वद्रूपं ज्ञातुमिच्छामि त्वद्रूपं ज्ञातुमिच्छामि तत्त्वतो राममुक्तये तत्त्वतो राममुक्तये अनायासेन येनाहम् अनायासेन येनाहम् मुच्येयं भवबन्धनात् मुच्येयं भवबन्धनात् कृपया वद मे राम कृपया वद मे राम येन मुक्तो भवाम्यहम् येन मुक्तो भवाम्यहम् साधुपृष्ठं महाबाहो साधुपृष्ठं महाबाहो वदामि शृणु तत्त्वतः वदामि शृणु तत्त्वतः वेदान्ते सुप्रतिष्ठोऽहम् वेदान्ते सुप्रतिष्ठोऽहम् वेदान्तं समुपाश्रय वेदान्तं समुपाश्रय वेदान्ताः के रघुश्रेष्ठ वेदान्ताङ्गे रघुश्रेष्ठ वर्तन्ते कुत्र ते वद वर्तन्ते कुत्र ते वद हनुमान् शृणु वक्ष्यामि हनुमान् शृणु वक्ष्यामि वेदान्तस्थितिमज्ञसा वेदान्तस्थितिमध्यसा निःश्वासभूतमे निःश्वासभूत मे विष्णो वेदा जातासु विस्तराः वेदा जातासु विस्तराः
तिलेषु तैलवद्वेदे तिलेषु तैलवद्वेदे वेदान्तः सुप्रतिष्ठितः वेदान्तः सुप्रतिष्ठितः रामवेदा कतिविधा रामवेदा कतिविधाः तेषां शाखाश्च राघव तेषां शाखाश्च राघव तासूपनिषदाः कास्यो तासूपनिषदाः कास्यो कृपया वद तत्त्वतः कृपया वद तत्त्वतः श्रीराम उवाच श्रीराम उवाच ऋग्वेदादिविभागेन ऋग्वेदादिविभागेन वेदाश्चत्वार ईरिताः वेदाश्चत्वार ईरिताः तेषां शाखा अनेकास्यो तेषां शाखानेकास्यो तासूपनिषदस्तथा आदुपनिषदस्तथा ऋग्वेदस्य तु शाखास्यो ऋग्वेदस्य तु शाखास्यो एकविंशतिसङ्ख्यकः एकविंशतिसङ्ख्यकः नवाधिकशतं शाखा नवाधिकशतं शाखा यजुषो मारुतात्मजा यजुषो मारुतात्मजा सहस्रसङ्ख्यया जाताः सहस्रसङ्ख्यया जाताः सहस्रसङ्ख्यया जाताः सहस्रसङ्ख्यया जाताः शाखा साम्नाः परन्तप शाखासाम्नाः परन्तप अथर्वणस्य शाखास्यो अथर्वणस्य शाखास्यो पञ्चाशद्भेदतो हरे पञ्चाशद्भेदतो हरे एकैकस्यास्तु शाखाया एकैकस्यास्तु शाखाय एकैकोपनिषन्मता
एकैकोपनिषन्मता तासामेकां ऋचं यश्च तासामेकां वृचं यश्च पठते भक्तितो मयि पठते भक्तितो मयि समत्सायुज्य पदवीं समत्सायुज्य पदवीं प्राप्नोति मुनिदुर्लभाम् प्राप्नोति मुनिदुर्लभा रामकेचिन्मुनिश्रेष्ठा रामकेचिन्मुनिश्रेष्ठा मुक्तिरेकेति चक्षिरे मुक्तिरेकेति चक्षिरे केचित्त्वन्नाम भजनात् केचित्त्वन्नाम भजनात् काश्यां तारोपदेशतः काश्यां दारोपदेशतः अन्ये तु साङ्ख्ययोगेन ये तु साङ्ख्ययोगेन भक्तियोगेन चापरे भक्तियोगेन चापरे अन्ये वेदान्तवाक्यार्थ अन्ये वेदान्तवाक्यार्थ विचरात् परमर्षयः विचरात् परमर्षयः सालोक्यादिविभागेन सालोक्यादिविभागेन चतुर्धा मुक्तिरीरिता चतुर्धा मुक्तिरीरिता कैवल्यमुक्तिरेकैव कैवल्यमुक्तिरेकैव परमार्थिकरूपिणी परमार्थिकरूपिणी दुराचाररतो वापि दुराचारतो वापि मन्नाम भजनात् कपे मन्नामभजनं कवे सालोक्यमुक्तिमाप्नोति सालोक्यमुक्तिमाप्नोति न तु लोकान्तरादिकम् न तु लोकान्तराधिकम् काश्यां तु ब्रह्मणालेऽस्मिन् काश्यां तु ब्रह्मणालेऽस्मिन् मृतो मत्तारमाप्नुयात् मृतो मत्तारमाप्नुयात् पुनरावृत्तिरहिताम् पुनरावृत्तिरहिताम् मुक्तिं प्राप्नोति मानवः मुक्तिं प्राप्नोति मानवः यत्र कुत्रापि वा काश्यां यत्र कुत्रापि वा काश्यां मरणे स महेश्वरः मरणे स महेश्वरः जन्तोर्दक्षिणकर्णे तु जन्तो दक्षिणकर्णे तु मत्तारं समुपादिशेत् मत्तारं समुपादिशेत् निर्धूताशेषपापौघो निर्धूतायेन पापोघो मत्सारोप्यं भजत्ययम् मत्सारोप्यं भजत्ययम् सैव सालोक्यसारूप्यम् सैव सालोक्यसारूप्य मुक्तिरत्यभिधीयते मुक्तिरत्यविधीयते सदाचाररतो भूत्वा सदाचाररतो भूत्वा द्विजो
नित्यम् अनन्यधीः द्विजो नित्यमनन्यधीः मयि सर्वात्मको भावो मयि सर्वात्मको भावो मत्सामीप्यं भजत्ययम् मत्सामीप्यं भजत्ययम् सैव सालोक्य सारूप्या सैव सालोक्य सारूप्य सामीप्या मुक्तिरिष्यते सामीप्या मुक्तिरिष्यते गुरुपद इष्टमार्गेण गुरुवर्दिष्टमार्गेण ध्यायन् मद्गुणमव्ययम् ध्यायन्मद्गुणमव्ययम् मत्सायुज्यं द्विजः सम्यग् मत्स्यायुज्यं द्विजः सम्यग् भजेत् भ्रमरकीटवत् भजे भ्रमरकीटवत् सैव सायुज्य मुक्तिः स्यात् सैव सायुज्य मुक्तिः स्यात् ब्रह्मानन्दकरी शिवा ब्रह्मानन्दकरी शिवा चतुर्विधा तु या मुक्तिर् चतुर्विधा तु या मुक्तिर् मधुपासनया भवेत् मधुपासनया भवेत् इयं कैवल्यमुक्तिस्तु इयं कैवल्यमुक्तिस्तु केनोपायेन सिद्ध्यति केनोपायेन सिद्ध्यति माण्डूक्यम् एकमेवाळम् माण्डूक्यम् एकमेवालम् मुमुक्षूणां विमुक्तये मुमुक्षूणां विमुक्तये तथाप्यसिद्धं चेज्ञानम् तथाप्यसिद्धं चेज्ञानम् दशोपनिषदं पठ दशोपनिषदं पठ ज्ञानं लब्ध्वा चिरादेव ज्ञानं लब्ध्वा चिरादेव मामकं धाम यास्यसि मामकं धाम यास्यसि तथापि दृढता न चेत् तथापि दृढता न चेत् विज्ञानस्य अञ्जनासुता विज्ञानस्याञ्जनासुता द्वात्रिंशत् संख्योपनिषदम् द्वात्रिंशत्सङ्ख्योपनिषदम् समभ्यस्य निवर्तय समाप्यस्य निवर्तय विदेहमुक्ता विच्छाच्छेत् विदेहमुक्ता विच्छाचेत् अष्टोत्तरशतं पठ अष्टोत्तरशतं पठ तासां क्रमश शान्तिं च तासां क्रमश शान्तिं च शृणु वक्ष्यामि तत्त्वतः शृणु वक्ष्यामि तत्त्वतः ईशकेन कटप्रश्न ईशकेन प्रश्न मुण्डमाण्डूक्यतैत्तरीः मुण्डमाण्डोग्रतैत्तरीः ऐतरेयं च छान्दोग्यम् ऐतरेयं च छान्दोग्यं बृहदारण्यकं तथा बृहदारण्यकं तथा ब्रह्मकैवल्यजाबाल ब्रह्मकैवल्यजाबाल श्वेताश्वोऽहंस आरुणिः श्वेतास्वोऽहंसारुणिः गर्भो नारायणो हंसो गर्भो नारायणो हंसो बिन्दुर्नादशिरः शिखा बिन्दुर्नादशिरश्रिता मैत्रायणी कौशितकी मैत्रायणी कौशिकी बृहज्जाबालतापनी बृहज्जाबालतापनी कालाग्निरुद्रमैत्रेयी कालाग्निरुद्रमैत्रेयी सुबालक्षुरिमन्त्रिका शुभालक्ष्मीमन्त्रिका सर्वसारं निरालम्बम् सर्वसारं निरालम्बम् रहस्यं वज्रसूचिकम् रहस्यं वज्रसूचिकम् तेजोनादध्यानविद्या तेजोनादध्यानविद्या योगतत्त्वात्मबोधकम् योगतत्त्वात्मबोधकम् परिव्राट् त्रिशिखी सीता परिभ्रातृशिखी सीता
चूडानिर्वाणमण्डलम् चूडानिर्माणमण्डलम् दक्षिणाशरभं स्कन्दम् दक्षिणाशरभं स्कन्दम् महानारायणाह्वयम् महानारायणाह्वयम् रहस्यं रामतपनम् रहस्यं रामतपनम् वासुदेवं च मुद्गलम् वासुदेवं च मुद्गलम् शाण्डिल्यं पैङ्गलं भिक्षुम् शाण्डिल्यं पैङ्गलं भिक्षुम् अहच्छारीरकं शिखा अर्चारीरकं शिखा तुर्यातीतसन्न्यास तुर्यातीतसन्न्यास परिव्राजाक्षमालिका परिव्राजाक्षमालिका अव्यक्तैकाक्षरं पूर्णा अव्यक्ताक्षरं पूर्ण सूर्याक्ष्याध्यात्मकुण्डिका सूर्याक्षाध्यात्मकुण्डिका सावित्र्यात्मा पाशुपतम् सावित्रात्मा पाशुपतम् परं ब्रह्मावधूतकम् परं ब्रह्मावधूतकम् त्रिपुरातपनं देवी त्रिपुरातपनं देवी त्रिपुरा कठभावना त्रिपुरा कटभावना हृदयं कुण्डली भस्म हृदयं कुण्डली भस्म रुद्राक्षगणदर्शनम् रुद्राक्षगणदर्शनम् तारासारमहावाक्य तारासारमहावाक्य पञ्चब्रह्माग्निहोत्रकम् पञ्चब्रह्माग्निहोत्रकम् गोपालतपनं कृष्णम् गोपालतपनं कृष्णम् याज्ञवाल्क्यं वराहकम् याज्ञवाक्यं वराहकम् शाठ्यायनी हयग्रीवम् शाट्यायनी हयग्रीवम् दत्तात्रेयं च गारुडम् दत्तात्रेयं च गारुडम् काली जाबाली सौभाग्य काली जावाणि सौभाग्य रहस्यर्च मुक्तिका रहस्यर्च मुक्तिका एवमष्टोत्तरशतम् एवमष्टोत्तरशतम् भावनात्रयनाशनम् भावनात्रयनाशनम् ज्ञानवैराग्यदं पुंसाम् ज्ञानवैराग्यदं पुंसाम् वासनात्रयनाशनम् वासनात्रयनाशनम् पूर्वोत्तरेषु विहित पूर्वोत्तरेषु विहिता तत्तच्छान्तिपुरःसरम् तत्तच्छान्तिपुरःसरम् वेदविद्यावृतस्नात वेदविद्यावृतस्नात देशिकस्य मुखात् स्वयम् देशिकस्य मुखात् स्वयम् गृहीत्वाष्टोत्तरशतम् गृहीत्वाष्टोत्तरशतम् ये पठन्ति द्विजोत्तमाः ये पठन्ति द्विजोत्तमाः प्रारब्धाक्षयपर्यन्तम् प्रारब्धाक्षयपर्यन्तम् जीवन्मुक्ता भवन्ति ते जीवन्मुक्ता भवन्ति ते ततः कालवशादेव ततः कालवशादेव प्रारब्धे तु क्षयं गते प्रारब्धे दुःखं गते वैदेहीं मामकीं मुक्तिं वैदेहीं मामकीं मुक्तिं यान्ति नास्त्यत्र संशयः यान्ति नास्त्यत्र संशयः सर्वोपनिषदां मध्ये सर्वोपनिषदां मध्ये सारमष्टोत्तरशतम् सारमष्टोत्तरशतम् सकृच्छ्रवणमात्रेण सकृच्छ्रवणमात्रेण सर्वाघौघनिकृन्तनम् सर्वागौगणिकृन्तनम् मायोपदिष्ठं शिष्याय मायोपदिष्टं शिष्याय तुभ्यं पवननन्दन तुभ्यं पवननन्दन
इदं शास्त्रं मयादिष्टम् इदं शास्त्रं मयादिष्टम् गुह्यमष्टोत्तरं शतम् गुह्यमष्टोत्तरं शतम् ज्ञानतो वापि ज्ञानतो वापि पठतां बन्धमोचकम् पठतां बन्धमोचकम् राज्यं देयं धनं देयं राज्यं देयं धनं देयम् याचत कामपूरणम् याचत कामपूरणम् इदमष्टोत्तरशतम् इदमष्टोत्तरशतम् न देयं यस्य कस्यचित् नास्तिकाय कृतघ्नाय नास्तिकाय कृतज्ञाय दुराचाररताय वै दुराचारताय वै मद्भक्ति विमुख्यापि मद्भक्तिविमुख्यापि शास्त्रकर्तेषु मुख्यते शास्त्रकर्तेषु मुख्यते गुरुभक्तिविहीनाय गुरुभक्तिविहीनाय दातव्यं न कदाचन दातव्यं न कदाचन सेवापराय शिष्याय सेवापराय शिष्याय हितपुत्राय मारुते हितपुत्राय मारुते मद्भक्ताय सुशीलाय मद्भक्ताय सुशीलाय कुलीनाय सुमेधसे कुलीनाय सुमेधसे सम्यक् परीक्ष्य दातव्यम् सम्यक् परीक्ष्य दातव्यम् एवमष्टोत्तरं शतम् एवमष्टोत्तरं शतम् यः पठेत् शृणुयाद्वापि यः पठेत् शृणुयाद्वापि समामेति न संशयः समामेति न संशयः विद्याः वै ब्राह्मणमाजगाम विद्याः वै ब्राह्मणमाजगान दिष्टिहमस्मि गोपायमासेव दिष्टिहमस्मि असूयकायानृजवेषठाय असूयकाय नृजवेषधाय मामा ब्रूया वीर्यवती तथा स्याम् मामा ब्रूया वीर्यवती तथा स्याम् यामेव विद्या श्रुतमप्रमत्तम् यामेव विद्या श्रुतमप्रमत्तम् मेधाविनं ब्रह्मचर्योपपन्नम् मेधाहमिन्नं ब्रह्मचर्योपपन्नम् तस्मा इमाम् उपसन्नाय सम्यक् तस्मा इमामुपसन्नाय सम्यक् परीक्षदद्याद् वैष्णवीमात्मनिष्ठम् परीक्षदद्याद् वैष्णवीमात्मनिष्ठम् अथ हैनम् अतहैनं श्रीरामचन्द्रं मारुतिः प्रपच्छ श्रीरामचन्द्रं मारुतिः प्रपच्छ ऋग्वेदादिविभागेन ऋग्वेदादिविभागेन पृथक् शान्तिमनुब्रूहीति पृथक् शान्तिमनुब्रूहीति सहोवाच श्रीरामः सहोवाच श्रीरामः ऐतरेयकौशीतकीनाद ऐतरेयकौशकीनाद बिन्द्वात्मप्रबोध बिम्बात्मप्रबोध निर्वाणमुद्गलाक्षमालिका निर्वाणमुद्गलाक्षमालिका त्रिपुरा सौभाग्य त्रिपुरा सौभाग्य बहुरुचानां बहुरुचानां ऋग्वेदगतानां ऋग्वेदगतानां
दशसङ्ख्यकानां दशसङ्ख्यकानाम् उपनिषदं वाङ्मे मनसीति शान्तिः उपनिषदं वाङ्मे मनसीति शान्तिः ईशावास्य ईशावास्य बृहदारण्य बृहदारण्यम् जाबाल चाबाल हंस परमहंस हंसपरमहंस सुबालमन्त्रिका सुबालमन्त्रिका निरालम्ब निरालम्ब शिखी ब्रह्मण त्रिशिखी ब्रह्मण मण्डल मण्डल ब्राह्मणद्वय ब्राह्मणद्वय तारक तारक पैङ्गल पैङ्गल भिक्षु उक्षु तुर्यातीताध्यात्म तुर्यातीताध्यात्मा तारसार तारसार याज्ञवाल्क्य याज्ञवाक्य साढ्यायनी मुक्तिकानां शाक्यायनी मुक्तिकानाम् शुक्लयजुर्वेदगतानां शुक्लयजुर्वेदगतानाम् एकोनविंशतिसङ्ख्यकानां एकोनविंशतिसङ्ख्यकानाम् उपनिषदं पूर्णमद इति शान्तिः उपनिषदं पूर्णमद इति शान्तिः कठवल्ली कथवल्ली कैत्तिरीयक ऐतिरीयक ब्रह्मकैवल्य ब्रह्मकैवल्य श्वेताश्वतर श्वेताश्वतर गर्भनारायण वनारायण अमृतबिन्दु अमृतबिन्दु अमृतनाद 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 कालाग्निरुद्र कालाग्निरुद्र छुरिका छुरिका सर्वसार सर्वसार सुकरहस्य सुकरहस्य तेजोबिन्दु ध्यानबिन्दु तेजोबिन्दु ज्ञानबिन्दु ब्रह्मविद्या ब्रह्मविद्या योगतत्त्व योगतत्त्व दक्षिणामूर्ति दक्षिणामूर्ति स्कन्दशारीरक स्कन्दशारीरक योगशिखैकाक्षर योगशिखैकाक्षर अक्षवधूत अक्षवधूत कठरुद्र कटरुद्र हृदययोग हृदययोग कुण्डलिनी कुण्डलिनी पंचब्रह्म पञ्चब्रह्म प्राणाग्निहोत्र प्राणिहोत्र वराह सत्तरण बलिसन्तरण सरस्वती रहस्यानां सरस्वती रहस्यानां कृष्णयजुर्वेदगतानां कृष्णयजुर्वेदगतानां द्वात्रिंशत्सङ्ख्यकानां द्वात्रिंशत्सङ्ख्यकानाम् उपनिषदम् उपनिषदाम् सहना भवत्विति शान्तिः सहना भवत्विति शान्तिः केन छान्दोग्यारुणी येन चान्दोग्यारुणी मैत्रायणी मैत्रायणी मैत्रेयी मैत्रेयी वज्रसूचिका वज्रसूचिका योगचूडामणि योगचूडामणि वासुदेव महत्सन्न्यास वासुदेव महत्सन्न्यास व्यक्तकुण्डिका व्यक्तकुण्डिका सावित्री रुद्राक्ष सावित्री रुद्राक्ष जाबाल जाबाल दर्शन दर्शन जाबालीनां जाबालीनां सामवेदगतानां सामवेदगतानां षोडशसङ्ख्यकानां षोडशसङ्ख्यकानाम् उपनिषदानाम् उपनिषदानाम् आप्यायन्त्विति शान्तिः आप्यायन्त्विति शान्तिः प्रश्नमुण्डुक प्रश्नमुण्डिका माण्डूक्याथर्वशिरो माण्डूक्याथर्वशिरो
अथर्वशिखा अथर्वशिखा बृहज्जाबालां बृहज्जाबालां सिंहां सिंहां आपनीं रावणीं नारदां नारदां परिव्राजकां परिव्राजकां सीताशरभां सीताशरभां महानारायणां महानारायणां रामरहस्यां रामरहस्यां रामतापनीं रामतापनीं शाण्डिल्यां शाण्डिल्यां परमहंसां परमहंसां परिव्राजकां परिव्राजकां अन्नपूर्णां अन्नपूर्णां सूर्यात्मां सूर्यात्मां पाशुपतां पाशुपतां परब्रह्म त्रिपुरां परब्रह्म त्रिपुरां तपनदेवी भावनां तपनदेवी भावनां ब्रह्मजाबालां ब्रह्मजाबालां गणपति महावाक्या गणपति महावाक्यां गोपालतपनां गोपालतपनां कृष्णहयग्रीवां कृष्णायग्रीवां दत्तात्रेयगारुडानां दत्तात्रेयगारुडानां अथर्ववेदकथानां अथर्ववेदकथानां एकत्रिंशत् संख्यकानां एकत्रिंशत् संख्यकानां उपनिषदां उपनिषदां भद्रं कर्णेभिरिति शान्तिः भद्रं कर्णेभिः शान्तिः मुमुक्षवः मुमुक्षवः पुरुषसाधनां पुरुषसाधनां तुष्टया चतुष्टया सम्पन्नाः सम्पन्नाः श्रद्धावन्तः श्रद्धावन्तः सुकुलभवं सुकुलभवं श्रोत्रियं श्रोत्रियं शास्त्रवात्सल्यां शास्त्रवात्सल्यां गुणवन्तमां गुणवन्तमां कुटिलं कुटिलं सर्वभूतहिते रतं सर्वभूतहिते रतं दयासमुद्रं सद्गुरुं दयासमुद्रं सद्गुरुं विधिवत् उपसंगम्य विविधोपसंगम्य उपहारपाणयोष्टोत्तरशतम् उपहारपाणयोष्टोत्तरशत उपनिषदम् उपनिषदम् विधिवत् अधीत्याश्रवणम् विधिवत् अधीश्याश्रवण मननम् मननं निधिध्यासनानि निधिध्यासनानि नैरन्तर्येण नैरन्तर्येण त्वा कृत्वा प्रारब्धक्षयात् देहा प्रारब्धक्षयात् देहः त्रयभङ्गम् त्रयभङ्गं प्राप्योपाधिं प्राप्योपाधि विनिर्मुक्ता विनिर्मुक्ता घटाकाशवत् घटाकाशवते परिपूर्णता विदेह मुक्तिः परिपूर्णता विदेह मुक्तिः सैव कैवल्य मुक्तिरिति सैव कैवल्यमुक्तिरिति अत एव तदेव ब्रह्मलोकस्थापि ब्रह्मलोकस्थापि ब्रह्ममुखात् ब्रह्ममुखात् वेदान्तश्रवणादि वेदान्तश्रवणादि कृत्वा कृत्वा तेन सह कैवल्यं तेन सह कैवल्यं लभन्ते लभन्ते अतः सर्वेषाम् अतः सर्वेषां कैवल्यमुक्तिर्ज्ञान कैवल्यमुक्तिर्ज्ञान मात्रेणोक्त मात्रेणोक्त न कर्म सांख्ययोगोपासनादिभिः न कर्म सांख्योपासनादिभिः इत्युपनिषत् इत्युपनिषत्
तथा हैनं श्रीरामचन्द्रं श्रीरामचन्द्रं मारुतिः प्रपच्छ मारुतिः प्रपच्च केयं वा केयं वा तत्सिद्धिः तत्सिद्धिः सिद्ध्या वा प्रयोजनमिति किं प्रयोजनमिति सहोवाच श्रीरामः सहोवाच श्रीरामः पुरुषस्य कर्तृत्वा पुरुषस्य कर्तृत्वा भोक्तृत्वा भोक्तृत्वा सुखदुःखादि सुखदुःखादि लक्षणश्चित्त लक्षणश्चित्त धर्मक्लेश धर्मक्लेश रूपत्वात् बन्धो भवति बन्धो भवति तन्निरोधनं जीवन्मुक्तिः तन्निरोधनं जीवन्मुक्तिः उपाधिविनिर्मुक्ता उपाधिविनिर्मुक्त घटाकाशवते घटाकाशवते उपाधिविनिर्मुक्त उपाधिविनिर्मुक्त घटाकाशवते घटाकाशवते प्रारब्ध प्रारब्ध क्षयात् क्षयाद् विदेहमुक्तिः विदेहमुक्तिः जीवन्मुक्ति जीवन्मुक्ति देहमुक्ति विदेहमुक्ति अष्टोत्तरशतोपनिषदः अष्टोत्तरशतोपनिषदः प्रमाणं प्रमाणं कर्तृत्वादिदुःख कर्तृत्वादिदुःख निवृत्तिद्वारा निवृत्तिद्वारा नित्यानन्दवाप्तिः नित्यानन्दाप्तिः प्रयोजनं भवति प्रयोजनं भवति तत्पुरुष तत्पुरुष प्रयत्न साध्यं भवति साध्यं भवति यथा पुत्रकामेष्टिना यदा पुत्रकामेष्टिना पुत्रं वाणिज्यादिना पुत्रं वाणिज्यादिना वित्तं वित्तं ज्योतिष्टोमेन ज्योतिष्टोमेन स्वर्गं तथा स्वर्गं तथा पुरुषप्रयत्न पुरुषप्रयत्न साध्य साध्य वेदान्तश्रवणादि वेदान्तश्रवणादि जनितसमाधीना जनितसमाधीना जीवन्मुक्त्यादिलाभो भवति जीवन्मुक्त्यादिलाभो भवति सर्ववासनाक्षयात् तल्लाभः सर्ववासनाक्षयातल्लाभः इति प्रथमोऽध्यायः इति प्रथमोऽध्यायः उच्छास्त्रं शास्त्रितं चेति उच्चास्त्रं शास्त्रितं चेति पौरुषं द्विविधं मतम् पौरुषं द्विविधं मतम् अत्रोच्छस्त्रमनार्थाय अत्रोच्छस्त्रमनार्थाय परमार्थाय शास्त्रितम्
परमार्थाय शास्त्रितम् लोकवासनया जन्तोः लोकवासनया जन्तोः शास्त्रवासनयापि च शास्त्रवासयनापि च देहवासनया ज्ञानम् देहवासनया ज्ञानम् यथा वन्नैव जायते यथा वह्नैव जायते द्विविधा वसनाव्यूहः विधिवसनाव्यूहः शुभश्चैवाशुभश्च तौ शुभश्चैवाशुभश्च तौ वासनौघेन शुद्धेन वासनौघेन शुद्धेन तत्र चेदानुनीयसे तत्र चेदानुनीयसे तत्क्रमेणाशुतेनैव तत्क्रमेण सुतेनैव मामकं पदमाप्नुहि मामकं पदमाप्नुहि अथ चेदशुभो भावः अचेदशुभो भावः त्वां योजयति सङ्कटे त्वां योजयति सङ्कटे प्राक्तनस्तादसो यत्नात् प्राक्तनस्तादसो यत्नात् जेतव्यो भवता कपे जेतव्यो भवता कपे शुभाशुभाभ्यां मार्गाभ्यां शुभाशुभाभ्यां मार्गाभ्यां वहन्ति वासनासि सरित् वहन्ति वासना सरीत् पौरुषेण प्रयत्नेन पौरुषेण प्रयत्नेन योजनीय शुभे पथि योजनीय शुभे पदि अशुभेषु समाविष्टम् अशुभेषु समाविष्टम् शुभेष्वेवात्वतारयत् शुभेष्वेवात्मतारयत् अशुभाच्चालितं याति अशुभाच्छालितं याति शुभं तस्मादपीतरात् शुभं तस्मादपीतरात् पौरुषेण प्रयत्नेन पौरुषेण प्रयत्नेन लालये चित्तबालकम् लालये चित्तबालकम् द्रागभ्यासवशाद्याति रागभ्यासवशाद्याति यदा ते वासनोदयम् यदा ते वासनोदयम् तदाभ्यासस्य साफल्यम् तदाभ्यासस्य साफल्यम् विद्धि त्वम् अमरिमर्दन विद्धि त्वम् अमरिमर्दन संदिग्धायामपि भ्रंशम् सन्दिग्धायामपि भ्रंशम् शुभामेव समाचर शुभामेव समाचर शुभायां वासनावृद्धौ शुभायां वासनावृद्धौ न दोषाय मरुत्सुत न दोषाय मरुत्सुत वासनाक्षय विज्ञान वासनाक्षय विज्ञान मनोनाशा महामते मनोनाशा महामते समकालं चिराभ्यस्ता समकालं चिराभ्यस्ता भवन्ति फलदामतः भवन्ति फलदामतः त्रय एवं समं यावन् त्रय एवं समं यावन् नाभ्यस्तश्चाश्च पुनः पुनः नाभ्यस्तश्चाश्च पुनः पुनः तावन्न पद संप्राप्तिर् तावन्न पद संप्राप्तिर् भवत्यपि समाशतैः भवत्यपि समासतैः एकैकशो निषेव्यन्ते एकैकशो निषेव्यन्ते यद्येते चिरमप्यलम् यद्येते चिरमप्ययम् तन्न सिद्धिं प्रयच्छन्ति तन्न सिद्धिं प्रयच्छन्ति मन्त्रा संकीर्तिता इव मन्त्रा संकीर्तिता इव
त्रिभिरेतैश्चिराभ्यस्तैर् त्रिभिरेतैश्चिराभ्यस्तैर् हृदय ग्रन्थयो दृढः हृदये ग्रन्थयो दृढः निःशङ्कमेव तृठ्यन्ति निःशङ्कमेव तृत्यन्ति विसच्छेदात् गुण इव विशच्छेदा गुण इव जन्मान्ता शताभ्यस्त जन्मान्ता शताभ्यस्त मिथ्य संसार वासना मिथ्या संसार वासना साचिराभ्यास योगेन साधिराभास्य योगेन विना न क्षीयते क्वचित् विना न क्षीयते क्वचित् तस्मात् सौम्य प्रयत्नेन तस्मात् सौम्य प्रयत्नेन पौरुषेण विवेकिना पौरुषेण विवेकिना भोगेच्छादं दुरतस्त्यक्त्वा भोगाच्छेदं दुरतश्चक्त्वा भोगेच्छां दूरतस्त्यक्त्वा भोगेच्छां दूरतश्चक्त्वा त्रयमेव समाश्रय त्रयमेव समाश्रय तस्माद् वासनया युक्तं तस्मात् वासनया युक्तं मनोबद्धं विदुर्बुधाः मनोबद्धं विदुर्बुधाः सम्यग् वासनया त्यक्तं सम्यग् वासनया युक्तं मुक्तम् इत्यभिधीयते मुक्तं यत्यभिधीयते मनोनिर्वासनी भावम् मनोनिर्वासनी भावम् आचराशु महाकपे आसरासु महाकवे सम्यगालोचनात् सत्यात् सम्यगालोचनात् सत्यात् वासना प्रविलीयते वासनात् प्रविलीयते वासना विलये चेतः वासना विलये चेतः सममायाति दीपवत् सममायाति दीपवत् वासनां सम्परित्यज्य वासनां सम्परित्यज्य मयि चिन्मात्र विग्रहे मयि चिन्मात्र विग्रहे यतिष्ठति गतो व्याघ्रः यतिष्ठति गतो व्याघ्रः सोऽहं सच्चित्सुखात्मकः सोऽहं सच्चित्सुखात्मकः समाधिम् अथ कार्याणि समाधिम् अथ कार्याणि मा करोतु वा मा करोतु वा हृदयेनात्त सर्वेहो हृदयेनात्त सर्वेहो मुक्तमेवोत्तमाशयः मुक्तमेवोत्तमाशयः नैष्कर्म्येण न तस्तस्य नैष्कर्म्येण ततस्तस्य तस्यार्थोऽस्ति न कर्मभिः तस्यास्तोऽस्ति न कर्मभिः न स साधनजाप्याभ्याम् न स साधनजाप्याभ्याम् यस्य निर्वासनं मनः यस्य निर्वासनं मनः सन्त्यक्त्वा सानमौन सन्त्यक्त्वा सानमौन धृतेनास्त्युत्तमं पदम् हृदेनास्युत्तमं पदम् वासनाहीनमाप्येत वासनाहीनमाप्येत चक्षुरादिन्द्रियं स्वतः चक्षुरादिन्द्रियं स्वतः प्रवर्तते बहिस्वार्थे बहिस्वार्थे वासना मात्र कारणम् वासना मात्रकारणम् अयत्नोपनते स्वाक्षी अयत्नोपनते स्वाक्षी
दृग्द्रव्येषु यताः पुनाः दृग्द्रव्येषु यथा पुनः नीरागमेव पतति नीरागमेव पतति तद्वत्कार्येषु धीरधिः तद्वत्कार्येषु धीरधिः भावसंवित् प्रकटिता भावसंवृत्तकथिता अनुरूपा च मारुते अनुरूपा च मारुते चित्तस्योत्युपरा चित्तस्योत् चित्तस्योत्पत्त्युपपरमा चित्तस्योत्पत्त्युपरमा वासना मुनयो विदुः वासना मुनयो विदुः दृढाभ्यस्तत्पदार्थैक दृढाभ्यस्तपदार्थैक भावनादति चञ्चलम् भावनादिनचरम् चित्तं सञ्जायते जन्म चित्तं सञ्जायते जन्म जरा मरणकारणम् जरामरणकारणम् वासनावशतः प्राण प्राण स्पन्दस्तेन च वासना बन्धस्तेन च वासना क्रियते चित्तबीजस्य क्रियते चित्तबीजस्य तेन बीजाङ्कुरक्रमः तेन बीजाङ्कुरक्रमः ते बीजे चित्तवृक्षस्य देवीजे चित्तवृक्षस्य प्राणस्पन्दनवासने प्राणस्पन्दनवासने एकस्मिंशतयो क्षीणे एतस्मिंश्चयो क्षीणे क्षिप्रं द्वे अपि नश्यतः चित्रं द्वे अभिनश्यतः असङ्गव् असङ्गव्या असङ्गव्यवहारात्वद्वात् असङ्गव्यवहारत्वात् भवभावनवर्जनात् भवभावनवर्जनात् शरीरनाशदर्शित्वात् शरीरनाशदर्शित्वात् वासना न प्रवर्तते वासना न प्रवर्तते वासना सम्परित्याग वासना परित्याग चित्तं गच्छत्यचित्तताम् चित्तं गच्छत्य चित्तताम् अवासनत्वात् सततम् अवासनत्वात् सततं यदा न मनुते मनः यदा न मनुते मनः अमनस्तातदोदेति अमनस्तादोदेति परमोपाशमप्रदाम् परमोपादमप्रदाम् अव्युत्पन्ना मना यावत् अनुव्युत्पन्ना मनोव्यावत् भावना ज्ञानतत्पदः भावनाज्ञानतत्पदः गुरुशास्त्रप्रमाणैस्तु गुरुशास्त्रप्रमाणैस्तु निर्णितं तावदाचर निर्णितं तावदाचर अवासनत्वात् सततम् अवासनत्वात् सततं यदा न मनुते मनः यदा न मनुते मनः अमनस्तातदोदेति अमनस्तादोदेति परमोपशमप्रदाम् परमोपशमप्रदाम् ततः पक्वकषायेन ततः पक्वकषायेन नूनं विज्ञातवस्तुना नूनं विज्ञानवस्तुना शुभोऽप्यसौ त्वया त्यज्यो शुभोऽप्यसौ त्वया त्यज्यो वासनौघो निराधिनाम् वासनौघो निराधिना विविधा चित्तनाशोऽस्ति विविधा चित्तनाशोऽस्ति सारूपो रूप एव च सारूपो रूप एव च जीवन्मुक्तस्वरूपस्य जीवन्मुक्तस्वरूपस्य अरूपो देहमुक्तिगः अरूपो देहमुक्तिगः अस्य नाशमिदानीं त्वाम् अस्य नाशमिदानीं त्वां पावने शृणु सादरम् पावने शृणुसादरम् चित्तानाशविधानं हि चित्तानाशविधानं हि यदा ते विद्यते पुनः यदा ते विद्यते पुनः मैत्र्यादिभिर्गुणैर्युक्तं मैत्र्यादिभिर्गुणैर्युक्तं शान्तिमेति न संशयः शान्तिमेति न संशयः भूयो जन्म विनिर्मुक्तं
भूयो जन्म विनिर्मुक्तम् जीवन्मुक्तस्य तन्मनः जीवन्मुक्तस्य तन्मनः स्वरूपसौ मनोनाशो सर्वपदो मनोरथो जीवन्मुक्तस्य विद्यते जीवन्मुक्तस्य विद्यते अरूपस्तु मनोनाशो अरूपस्तु मनोनाशो वैदेही मुक्तिगो भवेत् विदेहि मुक्तिगो भवेत् सहस्राङ्कुरशाखात्मा सहस्राङ्कुरशाखात्मा फलपल्लवशालिनः फलपल्लवशालिनः अस्य संसारवृक्षस्य अस्य संसारवृक्षस्य मनोमूलमिदं स्थितम् मनोमूलमिदं स्थितम् संकल्प एव तन्मन्ये संकल्प एव तन्मन्ये संकल्पो वशमेन तत् संकल्पो वशमेन तत् शोष्यासु यथा शोषम् शोष्यासु यथा शोषम् एति संसारपादपः एति संसारपादपः उपाय एक एवास्ति उपाय एक एवास्ति मनस्वस्य निग्रहे मनस्वस्य निग्रहे मनसोऽभ्युदयो नाशो मनसोऽभ्युदयो नाशो मनोनाशो महोदयः मनोनाशो महोदयः यमनो नाशमभ्येति यमनोनाशमभ्येति मनोन्यस्य हि शृङ्खला मनोन्यस्य हि शृङ्खला तावन्निशीव वेताळ तावन्निशीव वेताल वल्गन्ति हृदि वासनाः वदन्ति हृदिवासनाः एकतत्त्वदृढाभ्यासात् एकतत्त्वदृढाभ्यासात् यावन्न विजितां मनः यावन्न विजितामनः प्रक्षीणाचित्तदर्पस्य प्रक्षीणाचित्तदर्पस्य निगृहीतेन्द्रियद्विषः निगृहीतेन्द्रियद्विषः पद्मिन्या इव हेमन्ते पद्मिन्या इव हेमन्ते क्षीयन्ते भोगवासनाः क्षीयन्ते भोगवासनाः हस्तं हस्तेन संपीड्य हस्तं हस्तेन सम्पीड्य दन्तैर्दन्तान् विचूर्ण्य च दन्तान् विचूर्ण्य च अङ्गान्यङ्गैः समाक्रम्य अङ्गान्यङ्गे समाक्रम्य जायेदादौ स्वकं मनः जायेदादौ स्वकं मनः उपविश्योपविश्यैकम् उपविश्योपविश्येकम् चिन्तकेन मुहुर्मुहुः चिन्तकेन मुहुर्मुहुः न शक्यते मनोजेतुम् न शक्यते मनोजेतुम् विना युक्तिम् अनिन्दिताम् विना मुक्तिम् अनिन्दिताम् अंकुशेन विना मत्तो अंकुशेन विना मत्तो यथा दुष्टम् अतङ्गजः यथा दुष्टम् अतङ्गजः अध्यात्मविद्याधिगमः अध्यात्मविद्याधिगमः साधुसङ्गतिरेव च साधुसङ्गतिरेव च वासनासम्परित्यागः वासनासम्परित्यागः प्राणस्पन्दनिरोधनम् प्राणस्पन्दनिरोधनम् एतास्तायुक्तयः पुष्टाः एतास्तायुक्तयः पुष्टाः शान्तिचित्तजये किल शान्तिचित्तये किल सतीषु युक्तिश्वेतासु सतीषु युक्तिश्वेतासु यमन्ति ये हठान्नियमन्ति ये चेतसो दीपमुत्सृज्य चेतसो दीपमुत्सृज्य
विचिन्वन्ति तमोञ्जनैः विचिन्वन्ति तमोञ्जनैः विमूढा कर्तुमुद्युक्ता विमूढा कर्तुमुद्युक्ता ये हठाच्चेतसो जयम् ये हठा चेतसोऽजयम् ते निबध्नन्ति नागेन्द्रम् तेन बध्नन्ति नागेन्द्रम् उन्मत्तं विसतन्तुभिः उन्मत्तं विशसन्तुभिः बीजे चित्तवृक्षस्य वेवीजे चित्तवृक्षस्य वृत्तिव्रतति धारणः वृत्तिर्व्रततिधारणः एकं प्राणो परिस्पन्दो एकं प्राणो परिस्पन्दो द्वितीयं दृढभावना द्वितीयं दृढभावः सा हि सर्वगता संवित् सा हि सर्वगता संवित् प्राणास्पन्देन साल्यते प्राणास्पन्देन चाल्यते चित्तैकाग्र्याद्यतो ज्ञानम् चित्तेकाग्राह्यतो ज्ञानम् उक्तं समुपजायते उक्तं समुपजायते तत्साधनामथो ध्यानम् तत्साधनमतो ज्ञानम् यथावत् उपदिश्यते यथावदुपदिश्यते विनाप्यविकृतिं कृत्स्नं विनाप्यविकृतं कृत्स्नम् सम्भवव्यतया क्रमात् सम्भवयतया क्रमात् यशोरिष्टं च चिन्मात्रम् यतोरिष्टं च चिन्मात्रम् चिदानादं विचिन्त्यया चिदानादं विचिन्त्य अपानेष्टाङ्गते प्राणो अपानेष्टाङ्गते प्राणो यावन्ना भूयितो हृदि यावन्ना भूयितो हृदि तावसा कुम्भकवक्षा तावता कुम्भकावस्था तावत्सा कुम्भकावस्था तावस्था कुम्भकावस्था योगिभिर्नान्युभूयते योगिभिर्नानुभूयते बहिरस्ताङ्गते प्राणे बहिरसाङ्गते प्राणे यावन् अपान उद्गतः यावन् अपान उद्गतः तावत् पूर्णं समावस्थम् आवत्पूर्णं समावस्थम् बहिष्टं कुम्भकं विदुः बहिष्टं कुम्भकं विदुः ब्रह्माकारम् अनोवृत्तिम् ब्रह्माकारं मनोवृत्ति प्रवहोऽहं कृतं विना प्रभवोऽहं कृतं विना सम्प्रज्ञात समाधि स्यात् सम्प्रज्ञात समाधि स्यात् ध्यानाभ्यास प्रकर्षतः ध्यानाभ्यासा प्रकर्षतः प्रशांत वृत्तिकं चित्तम् प्रशान्तवृत्तिकं चित्तम् परमानन्ददायकम् परमानन्ददायकम् असम्प्रज्ञात नामायाम् असम्प्रज्ञातनामाय समाधिर्योगिनां प्रियः समाधिर्योगिनां प्रियः प्रभाशून्यं मनःशून्यं प्रभाशून्यं मनःशून्यं बुद्धिशून्यं चिदात्मकम् बुद्धिशून्यं चिदात्मकम् अतद्वया वृत्तिरूपौ अतद्वया वृत्तिरूपौ अतद्व्यावृत्तिरूपोऽसौ अतद्वावृत्तिरूपोऽसौ समाधिर्मुनिभावितः समाधिर्मुनिभावितः ऊर्ध्वपूर्णमधः पूर्णम् ऊर्ध्वपूर्णमदः पूर्णम् मध्यपूर्णं शिवात्मकम् मध्यपूर्णं शिवात्मकम्
साक्षात् विधिमुखो ह्येष साक्षात् विमुखो ह्येष समाधिः परमार्थिकः समाधि परमार्थिकः दृढभावनया त्यक्ता दृढभावनया त्यक्ता पूर्वपारविचारणम् पूर्वपारविचारणम् यदा दानं पदार्थस्य यदा दानं पदार्थस्य वासनास प्रकीर्तिताः वासनासप्रकीर्तिताः भावितं तीव्रसंवेगात् भावितं तीव्रसंवेगात् आत्मना यत्तदेव सः आत्मना यत्तदेव सः भवत्याशु कपि श्रेष्ठ भवित्याशु कपि श्रेष्ठ गतेतर वासनः विगतेतरवासनः तादृग्रूपो हि पुरुषो तादृग्रूपो हि पुरुषो वासना विवशीकृताः वासना विवशीकृताः सम्पश्यति यदैवैतत् सम्पश्यति यदेवैतत् स्वरूपं न जहाति तत् सद्वस्त्वीति विमुह्यते सद्वस्त्वीति विमुह्यते वासनावेगवैचित्र्यात् वासनामेघवैचित्र्यात् स्वरूपं न जहाति तत् स्वरूपं न जहाति तत् भ्रान्तं पश्यति दुर्दृष्टिः भ्रान्तं पश्यति दुर्दृष्टिः सर्वमादवसादिव सर्वमाधवसादिव वासना द्विविधा प्रोक्ता वासना द्विविधा प्रोक्ता शुद्धा च मलिना तथा शुद्धा च मलिना तथा मलिना जन्म हेतु स्यात् मलिना जन्म हेतुः स्यात् शुद्धा जन्म विनाशिनी शुद्धा जन्म विनाशिनी अज्ञाना सुघनाकारा अज्ञानासुघनाकारा घनाहंकरशालिनी करशालिनी पुनर्जन्मकरी प्रोक्ता पुनर्जन्मकरी प्रोक्ता मलिना वासना बुधैः मलिना वासना बुधैः पुनर्जन्माङ्कुरं त्यक्त्वा पुनर्जन्माङ्कुरं त्यक्त्वा स्थितिः सम्भ्रष्टबीजवत् श्रीसम्भृष्टबीजवत् बहुशास्त्रकथा कण्ठा बहुशास्त्रकथा कण्ठा रोमन्थेन वृथैव किम् रोमन्थेन वृथैव किम् अन्वेष्टाव्यं प्रयत्नेन अन्वेष्टाव्यं प्रयत्नेन मारुते ज्योतिरन्तरम् मारुते ज्योतिरन्तरम् दर्शनादर्शने हित्वा दर्शनादर्शने हित्वा स्वयं केवलरूपतः स्वयं केवलरूपतः य आस्ते कपिशार्दूल यस्ते कपिशार्दूल ब्रह्म सा ब्रह्मवित् स्वयं ब्रह्म च ब्रह्मवित् स्वयम् अधीत्या चतुरो वेदान् अधीत्या चतुरो वेदान् सर्वशास्त्राण्यनेकशः सर्वशास्त्राण्यनेकशः ब्रह्मतत्त्वं न जानाति ब्रह्मतत्त्वं न जानाति दर्वीपाकरशं यथा दर्विपाकरशं यदा देहाशुचिगन्धेन त्वदेव शुचिगन्धेन नाविरज्येत्ययः पुमान् नाविरज्येत यः पुमान् विरागकारणं तस्य विरागकारणं तस्य किमन्यात् उपदिश्यते किमञ्जानुपयुष्यते अत्यन्तमलिनो देहो अत्यन्तमलिनो देहो
देहि चात्यन्त निर्मलाः देहि चात्यन्त निर्मलाः उभयोरन्तरं ज्ञात्वा उभयोरन्तरं ज्ञात्वा कस्य शौचं विधीयते कस्य शौचं विधीयते बद्धो हि वासना बद्धो हि वासनाबद्धो मोक्षस्याद् वासनाक्षयः मोक्षस्याद् वासनाक्षयः वासनां सम्परित्यज्य वासनां सम्परित्यज्य मोक्षार्थित्वमपि त्यज मोक्षादित्वमपि त्यज मानसीर्वा सनः पूर्वम् मानसेवासनः पूर्वम् त्यक्त्वा विषयवासनाः त्यक्त्वा विषयवासनाः मैत्र्यादिवासनानां ग्रहाणामलवासनाः ग्रहाणमलवासनाः ताप्यतः परित्यज्य साप्यतः परित्यज्य ताभिर्व्यवहरन्नपि ताभिर्व्यवहरन्नपि अन्तः शान्तसमस्नेहो अन्तःशान्तसमस्नेहो भवचिन्मात्र वासनः भवचिन्मात्रवासनः तामप्यथ परित्यज्य तामप्यपरित्यज्य मनोबुद्धिसमन्विताम् मनोबुद्धिसमन्विताम् शेषस्थिरसमाधानो शेषस्थिरसमाधानो मयि त्वं भवमारुते मयि त्वं भवमारुते अशब्दमस्पर्शमरूपमव्ययम् अशब्दमस्पर्शमरूपमव्ययम् तथा रसं नित्यमगन्धवाच्यते तथा रसं नित्यमगन्धवाच्यते अनामगोत्रं मम रूपमीदृशम् अनामगोत्रं मम रूपमीदृशम् भजस्व नित्यं पवनात्मजातिहन् भवस्य नित्यं भवनात्मजातिहन् दृशिस्वरूपं गगनोपमं परम् स्वरूपं गगनोपरं परम् सकृद्विभातं त्वजमेकमक्षरम् सकृद्विभातं त्वजमेकमक्षरम् अलेपकं सर्वगतं यदद्वयम् अलेपकं सर्वगतं यदद्वयम् तदेव चाहं सकलं विमुक्तो तदेव चाहं सकलं विमुक्तो दृशिस्तु शुद्धोऽहमविक्रियात्मको दृशिस्तु शुद्धोऽहमविक्रियात्मको न मेऽस्ति कश्चिद् विषयस्वभावतः न मेऽस्ति कश्चिद् विषयस्वभावतः पुरस्तिरश्चोर्ध्वमधश्च सर्वतः पुरश्चिरश्चोर्ध्वमधश्च सर्वतः सपूर्णभूवाहमिति भावय अजोमरश्चैव तथोजरामृतः अजोमरश्चैव ततोऽर्जरोऽमृतः स्वयं प्रभः सर्वगतोऽहमव्ययः स्वयं प्रभः सर्वगतोऽहमव्ययः न कारणं कार्यमतीत्य निर्मलः न कारणं कार्यमतीत्य निर्मलः सदैव तृप्तोऽहमतीह भावय सदैव तृप्तोऽहमतीह भावय जीवन्मुक्तपदं त्यक्त्वा जीवन्मुक्तपदं त्यक्त्वा स्वदेहे कालषत्कृते स्वदेहे कालसत्कृते विशत्य देहमुक्तत्वं विशत्य देहमुक्तत्वं पवनो स्पन्दतामिव पवनो स्पन्दतामिव तद्विष्णोः तद्विष्णोः परमं पदं परमं पदं सदा पश्यन्ति सूरयः तदा पश्यन्ति सूरयः दिवि इव चक्षुरततम् दिवि चक्षुरा सतम्
तद्विप्रासो तद्विप्रासो विपण्यवो विपण्यवो जागृवंशाः समिन्धते विष्णोर्यत्परमं पदम् विष्णोर्यत्परमं पदम् ॐ सत्यमित्युपनिषत् ॐ सत्यमित्युपनिषत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरि ओम् तत्सत् सर्वं भगवच्छ्रीत्यानन्दपरमशिवपादुकार्पणमस्तु ॐ नित्यानन्दम् I bless you all. Let you all open all your three eyes and manifest the powers of Mahasadashiva. Om Nityananda Paramashivoham. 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 Om Nityananda Paramashivoham.
परमशिवोऽहम् ॐ नित्यानन्द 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 परमशिवोऽहम्